गुरुभ्यो नमः। हरिः श्री ब्रह्मपुराणान्तर्गत श्री जगन्नाथ सहस्रनाम स्तोत्रम्। देवदानव गन्धर्व यक्ष विद्याधरोरगैः सेव्यमानं सदाचारु कोटि सूर्य समप्रभम् ध्यायेन्नारायणं देवं चतुर्वर्गबलप्रदम्। जय कृष्ण जगन्नाथ जय सर्वाधिनायकः जयाशेष जगद्वन्द्य पादाम्भोज नमोऽस्तु ते। युधिष्ठिर उवाच, यस्य प्रसादात्तु सर्वं यस्तु विष्णुपरायणः यस्तु दाता विधाता च यस्य सत्यं परो भवेत्। यस्य मायामयं जालं त्रैलोक्यं सचराचरम् मर्त्यांश्च मृगतृष्णायां भ्रामयत्यपि केवलम्। नमाम्यहं जगत्प्रीत्या नामानि च जगत्पतेः बृहत्या कथितं यच्च तन्मे कथय साम्प्रतम्। भीष्म उवाच, युधिष्ठिर महाबाहो कथयामि शृणुष्व मे जगन्नाथस्य नामानि पवित्राणि शुभानि च। मायया यस्य संसारो व्यापृतः सचराचरः यस्य प्रसादाच्च ब्रह्माणं सृष्ट्वा पाति च सर्वदा। ब्रह्मादिदश दिक्पालान् माया विमोहितान् खलु यस्य चेष्टावरोहश्च ब्रह्माण्डखण्डगोचरः। दया वाममथा यस्य सर्वभूतेषु सर्वगः सत्यधर्म विभोषस्य जगन्नाथस्य सर्वतः। कथयामि सहस्राणि नामानि तव चानघ। विनियोगः। ॐ अस्य श्रीमातृकामन्त्रस्य श्रीवेदव्यास ऋषिः अनुष्टुप् छन्दः श्रीजगन्नाथो देवता भगवतः श्रीजगन्नाथस्य प्रीत्यर्थे सहस्रनाम पाठने विनियोगः। ध्यानम्। नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थम् सर्वालङ्कारयुक्तं नवगणरुचिरं संयुतं चाग्रजेन भद्राया वामपार्श्वे रतचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यम् वेदानां सारं ईशं स्वजनपरिवृतं ब्रह्मदारो स्मरामि। अथ सहस्रनामस्तोत्रम्। श्रीभगवानुवाच, चतुर्भुजो जगन्नाथ कण्ठशोभितकौस्तुभः पद्मनाभो वेदगर्भचन्द्रसूर्यविलोचनः जगन्नाथो लोकनाथो नीलाद्रीशपरो हरिः दीनबन्धुर्दया सिन्धु कृपालु जनरक्षकः अम्बुपाणि चक्रपाणि पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापि सुरेश्वरः लोकराजो देवराजः शक्रो भूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तपुरुषोत्तमः। तार्क्ष्योऽध्यात्मविनाशो। काव्याय कल्पतरु विमला प्रीतिवर्धनः। बलभद्रो वासुदेवो माधवो मधुसूदनः। दैत्यारी पुण्डरीकाक्षो वनमाली बलप्रियः। ब्रह्म विष्णु वृष्णि वंशो मुरारी कृष्ण केशवः। श्रीराम सच्चिदानन्दो गोविन्द परमेश्वरः। विष्णुर्जिष्णु महाविष्णु प्रभ विष्णु महेश्वरः। लोककर्ता जगन्नाथो महीकर्ता महायशाः। महर्षि कपिलाचार्यो लोकचारी सुरो हरिः। आत्मा च जीवपालश्च शूर संसारपालकः। एको नेको मम प्रियो ब्रह्मवादि महेश्वरः। विभुजश्च चतुर्बाहु शतबाहु सहस्रकः। पद्मपत्र विशालाक्ष पद्मगर्भपरो हरिः। पद्महस्तो देवपालो दैत्यारी दैत्यनाशनः। चतुर्मूर्ति चतुर्बाहु चतुरानन सेवितः। पद्महस्तचक्रपाणि शङ्खहस्तो गदाधरः। महावैकुण्ठवासी च लक्ष्मी प्रीतिकरः सदा। विश्वनाथ प्रीतिदश्च सर्वदेव प्रियङ्करः। विश्वव्यापी दारुरूपचन्द्र सूर्य विलोचनः। गुप्तगङ्गोपलब्धिश्च तुलसी प्रीतिवर्धनः। जगदीश श्रीनिवास श्रीपति श्रीगदाग्रजः। सरस्वती मूलाधार श्रीवत्स श्रीदयानिधिः। प्रजापति भृगुपति भार्गवो नीलसुन्दरः। योगमाया गुणारूपो जगद्योनेश्वरो हरिः। आदित्य प्रलयोद्धारी आदौ संसारपालकः। कृपाविष्ट पद्मपाणि अमूर्ति जगदाश्रयः। पद्मनाभो निराकार निर्लिप्त पुरुषोत्तमः। कृपाकर जगद्व्यापी श्रीकर शङ्कशोभितः। समुद्रकोटि गम्भीरो देवता प्रीतिदः सदा। सुरपतिर्भूतपति ब्रह्मचारी पुरन्दरः। आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जले स्थितः। ब्रह्म विष्णुधृतिपाल परमो अमृतदायकः। परमानन्द सम्पूर्ण पुण्यदेव परायणः। धनी च धनदाता च धनगर्भो महेश्वरः। पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः। देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः। जगत्पतिसुराचार्यो जगद्व्यापी जितेन्द्रियः। महामूर्तिर्विश्वमूर्तिर्महाबुद्धिपराक्रमः। सर्वबीजार्थचारी च द्रष्टा वेदपतिः सदा। सर्वजीवस्य जीवश्च गोपतिर्मरुतां पतिः। मनोबुद्धिरहङ्कार कामादिक्रोधनाशनः। कामदेवः कामपालः कामान् कामवल्लभः। शत्रुनाशी कृपा सिन्धु कृपालु परमेश्वरः। देवत्राता देवमाता भ्राता बन्धुः पिता सखा। बलभद्रतनूरूप विश्वकर्मा बलो बलः। अनेकमूर्ति सततं सत्यवादी सतां गतिः। लोक ब्रह्म बृहद् ब्रह्म स्थूल ब्रह्म सुरेश्वरः। जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः। दुर्गपालक्षेत्रनाथो रतीशो रतिनायकः। बली विश्वबलाचारी बलदो बलिवामनः। दरहासः परम परपालकः। अकारादिमकारान्तो मध्योकारस्वरूपदृक्। स्तुतिस्थायी सोमपाश्च स्वाहाकारस्वदाकरः। मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः। परशुरामो महावीर्यो रामो दशरथात्मजः। देवकीनन्दनश्रेष्ठो नृहरिर्नरपालकः। वनमाली देहधारी पद्ममाली विभूषणः। मल्लिकामालाधारी च छाती जुति प्रियः सदा। बृहत्पिता महापिता ब्राह्मणो ब्राह्मणप्रियः। कल्पराजः खगपति देवेशो देववल्लभः। परमात्मा बलो राज्ञां माङ्गल्यं सर्वमङ्गलः। सर्वबलो देवदारी राज्ञां च बलदायकः। नानापक्षी पतङ्गानां पावनो परिपालकः। वृन्दावनविहारी च नित्यस्थलविहारकः। क्षेत्रपालो मानवश्च भुवनो भवपालकः। सत्त्वं रजस्तमो बुद्धिरहङ्कारपरोऽपि च। आकाशान्गर्रविः सोमो धरित्री धरणीधरः। निश्चिन्तो योगनिद्रश्च कृपालु देहधारकः। सहस्रशीर्ष श्रीविष्णो नित्यो जिष्णुर्निरालयः। कर्ता हर्ता च धाता च सत्यदीक्षादिपालकः। कमलाक्षस्वयम्भूतः कृष्णवर्णो वनप्रियः। कल्पद्रुमपादपारिकल्पकारी स्वयं हरिः। देवानां च गुरुः सर्वदेवरूपो नमस्कृतः। निगमागमचारी च कृष्णगम्यः स्वयं यशः। नारायणो नराणां च लोकानां प्रभुरुत्तमः। जीवानां परमात्मा च जगद्वन्द्यपरो यमः। भूतवासी परोक्षश्च सर्ववासी चराश्रयः। भागीरथी मनोबुद्धिभवमृत्युपरिस्थितः। संसारप्रणयी प्रीतसंसाररक्षकः सदा। नानावर्णधरो देवो नानापुष्पविभूषणः। नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः। मायाधरो वर्णधारी योगीश श्रीधरो हरिः। महाज्योतिर्महावीर्यो बलवांश्च बलोद्भवः। भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः। सरस्वती सुराचार्यः सुरदेव सुरेश्वरः। अष्टमूर्तिधरो रुद्र इच्छामूर्तिः पराक्रमः। महानागपतिश्चैव पुण्यकर्मा तपश्चरः। दीनपादीनपालश्च दिव्यसिंहो दिवाकरः। अनभोक्ता स भोक्ता च हविर्भोक्ता परोपरः। मन्त्रतो ज्ञानधाता च सर्वधाता परो हरिः। परार्धिः परधर्मा च सर्वधर्म नमस्कृतः। क्षमादश्च दयादश्च सत्यतः सत्यपालकः। कंसारी केशिनाशी च नाशनो दुष्टनाशनः। पाण्डवप्रीतिदश्चैव। जगत्पालकः। जगद्दाता जगत्कर्ता गोपगोवत्सपालकः। सनातनो महाब्रह्म फलतः कर्मचारिणाम्। परमः परमानन्दः परार्तिः परमेश्वरः। शरणः सर्वलोकानां सर्वशास्त्र परिग्रहः। धर्मकृति महाधर्म धर्मात्मा धर्मबन्धवः। मनःकर्ता महाबुद्धिर्महामहिमदायकः। भूर्भुवः सुवो महामूर्तिः भीमो भीमपराक्रमः। पत्यभूतात्मको देवः पत्यमूर्तिः परात्परः। विश्वकारो विश्वकर्मः सुरच्च सुरेश्वरः। भुवनेशः सर्वव्यापी भवेश भवपालकः। दर्शनीय चतुर्वेद शुभान् गोलोकदर्शनः। श्यामलः शान्तमूर्तिश्च सुशान्तश्चतुरोत्तमः। सामप्रीतिश्च ऋक्प्रीति यजुषो धर्मणप्रियः। श्यामचन्द्रचतुर्मूर्तिश्चतुर्बाहु चतुर्गतिः। महाज्योति महामूर्ति महाधाम महेश्वरः। अगस्तिवरदाता च सर्वदेव पितामहः। प्रह्लादस्य प्रीतिकरो ध्रुवाभिमानतारकः। मण्डितः सुतनूर्दाता साधु भक्तिप्रदायकः। ओंकारश्च परं ब्रह्म ॐ निरालम्बनो हरिः। सद्गतिः परमोहंसो जीवात्मा जननायकः। मनश्चिन्त्य चित्तहारी मनोज्ञाश्च पराधिकः। ब्राह्मणो ब्रह्मजातीनाम् इन्द्रियाणां गतिप्रभुः। त्रिपादात् पूर्वसम्भूतो विराट् सुरेश्वरः। परात्परः परपाद पद्मस्थकमलासनः। नानासन्देह विषयतत्त्वज्ञानाभिनिवृतः। सर्वज्ञश्च जगद्बन्धु मनोजज्ञातकारकः। मुखसम्भूत बिभ्रस्तु बाहु सम्भूतराजकः। शूरो वैश्यपथो भूतः शूद्रो नित्योपनित्यकः। ज्ञानी मानी वर्णदश्च सर्वदः सर्वभूषितः। अनादिवर्ण सन्देहो नानाकर्मोपरिस्थितः। श्रद्धादिधर्म सन्देहो ब्रह्मदेहस्मिताननः। शम्बरारी वेदपतिः सुकृतः सत्त्ववर्धनः। सकलं सर्वभूतानां सर्वधाता जगन्मयः। सर्वभूतहितैषी च सर्वप्राणिहिते रतः। सर्वदा देहधारी च भटको भटुकः सदा। सर्वकर्म विधाता च ध्यानतः करुणात्मकः। पुण्यसम्पत्तिदाता च कर्ता हर्ता तथैव च। सदा नीलाद्रिवासी च नतास्यश्च पुरन्दरः। नरो नारायणो देवो निर्मलो निरुपद्रवः। ब्रह्मशम्भुः सुरश्रेष्ठः कम्बुपाणि बलोऽर्जुनः। जगद्दाता चिरायुश्च गोविन्द गोपवल्लभः। देवदेवो महाब्रह्म महाराजो महागतिः। अनन्तो भूतनाथश्च अनन्तो भूतसम्भवः। समुद्रपर्वतानां च गन्धर्वाणां तथाश्रयः। श्रीकृष्णो देवकी पुत्रो मुरारिर्वेणुहस्तकः। जगत्स्थायी जगद्व्यापी सर्वसंसारभूतिदः। रत्नगर्भो रत्नहस्तो रत्नाकरसुतापतिः। कन्दर्परक्षाकारी च कामदेव पितामहः। कोटि भास्कर संज्योति कोटि चन्द्र सुशीतलः। कोटि कन्दर्प लावण्य काममूर्ति बृहत्तपः। मथुरापुरवासी च द्वारिको द्वारिकापतिः। वसन्त ऋतुनाथश्च माधव प्रीतिदः सदा। श्याम बन्धुर्घनश्यामो घना घन समद्युतिः। अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत्। सत्यनाथः सत्यचारी सत्यवादी सदा स्थितः। चतुर्मूर्ति चतुर्बाहु चतुर्युगपतिभवः। रामकृष्णो युगान्तश्च बलभद्रो बलो बलिः। लक्ष्मीनारायणो देवः शालग्रामशिलाप्रभुः। प्राणोपानः समानश्च दानव्यानौ तथैव च। पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः। यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः। जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः। फलश्रुति एवं नाम सहस्रेण स्तवोऽयं पठ्यते यदि। पाठं पाठ्यते यत्तु शृणुयात् अपि मानवः। सहस्राणां शतेनैव यज्ञेन परिपूजते। यत्पुण्यं सर्वतीर्थेषु वेदेषु च विशेषतः। तत्पुण्यं कोटिगुणितम् अचिराल्लभ्यते नरः। जगन्नाथस्य नामानि पुण्यानि सफलानि च। विद्यार्थी लभते विद्यां योगार्थी योगमाप्नुयात्। कन्यार्थी लभते कन्यां जयार्थी लभते जयम्। कामार्थी लभते कामं पुत्रार्थी लभते सुतम्। क्षत्रियाणां प्रयोगेन सङ्ग्रामे जयतः सदा। वैश्यानां सर्वधर्मः स्यात् शूद्राणां सुखमेतते। साधूनां पतथो नित्यं ज्ञानदः फलदत्तता। नापवादं न दुःखं च कदाच लभते नरः। सर्वसौख्यं फलं प्राप्य चिरञ्जीवी भवेन्नरः। शृणु राजन्महाबाहो महिमानं जगत्पतेः। यस्य स्मरणमात्रेण सर्वपापैः प्रमुच्यते। जगन्नाथं लोकनाथं पठते यः सदा शुचिः। कलिकालोद्भवं पापं तत्क्षणात् तस्य नश्यति। इति श्रीब्रह्मपुराणे भीष्मयुधिष्ठिरसंवादे श्रीजगन्नाथसहस्रनामस्तोत्रम् सम्पूर्णम्।